श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीसौरिराजभुजङ्गं प्रसन्नाम्बुजाक्षं लसत्केशपाशं स्फुटत्तुङ्गनासं स्फुरन्मन्दहासं प्रयोगात्तचक्रं सशङ्खाभिरामं परं पद्मनाभं भजे शौरिराजं। सुरचारुपुण्ड्रं लसद्यज्ञसूत्रं चलत्पीतचेलं तटित्तुल्यवेगं क्वणन्नूपुराड्य भ्रमन्पादपद्मं सुभोषोज्ज्वलङ्गं भजे शौरिराजं। द्युमच्चारुगन्धं ज्वलद्वीपराशिं नदद्वेदघोषं डमद्वादनादं लसच्चारुवेषं मिलत्साधुसङ्गं नमद्भक्तवर्गं भजे शौरिराजं। पतिं पद्मजायाः क्षमाकान्तमीड्यं गतिं सज्जनानां गुरुत्मत्सु पूज्यं नमद्भक्तपालं नरोत्तमं समाद्यं भवाम्बोधिपोतं भजे शौरिराजं। शुभे नित्यवापीतटे कृष्णपुर्यां सुधासिन्धुकन्यायुतं पद्मिनीशं चिदानन्दमूर्तिं चिरण्डीमनोज्ञं सतां बन्धुमीशं भजे शौरिराजं। मुदा माघमासे महाद्भे स्तुतीर्थं विहारं भजन्तं सुदाशश्च पूज्यं मनोहारिवेषान् ददन्तं लसन्तं सदानन्दपूर्णं भजे शौरिराजं। परव्यूहभेदैः द्विवच्चावतारैः तथान्यैः स्वरूपैः समर्चां भजन्तं वसन्ते ह्यदाब्जे सतां योगिवर्यैः सदा ध्यायमानं भजे शौरिराजं। खगेशं भुजङ्गं तुरङ्गं प्लवङ्गं मृगेन्द्रं सुमञ्चं विमानं रथं च अलङ्कारभेदैः समारुह्य प्रीत्या स्वपुर्यां चरन्तं भजे शौरिराजं। तरण्डे प्रदीप्ते प्रियाभिः समेत्य तटाके सुरम्ये प्लुतिं सम्भजन्तं सुडोलादिरूढं स्वलङ्कारवेषैः मनोहारिणं तं भजे शौरिराजं। पुरे सौदरम्ये वने कृष्णनाम्नि दयापूर्णमूर्तिं सदा सुन्दराङ्गं प्रियाश्लिष्टगात्रं पृथापुत्रमित्रं परब्रह्मरूपं भजे शौरिराजं। भुजङ्गप्रयातेन वृत्तेन भक्त्या शठारातिनाम्ना कृतं स्तोत्रमेतत् रथाङ्गप्रयोगे प्रसिद्धं प्रणम्य विभं शौरिराजं सुखं सन्तनोतु इति शौरिराजभुजङ्गं समाप्तम्।